हरिः ओम् श्रीगुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share with others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sloka 6. Dhenukasura's servants also came as jackals. O Lord, you and your elder brother easily defeated them, throwing them against the palm trees as if they were small berries. ஆறாவது ஸ்லோகம். தேனுகாசுரனின் உதவியாளர்கள் அனைவரும் நரிகளாக உருவெடுத்து தாக்க வந்தனர். இறைவா, நீ மற்றும் உன் சகோதரர் பலராமன் அவர்களை சிறிய பழங்களை பனைமரத்தில் வீசி எறிவது போல் எளிதில் தோற்கடித்தீர்கள். श्रीमन्नारायणीयं दशकं 53 श्लोका 6 तदीयभृत्यान् अपि जम्बुकत्वेन उपागतान् अग्रजसंयुतः त्वम् अग्रजसंयुतस्त्वम् तदीयभृत्यानपि जम्बुकत्वेन उपागतानग्रजसंयुतस्त्वम् जम्बुफलानि इव तदा निरास्थः जम्बुफलानीव तदा निरास्थः तालेषु खेलन् भगवन् निरास्थः तालेषु खेलन् भगवन् निरास्थः जम्बूफलानीव तदा निरास्थः तालेषु खेलन् भगवन् निरास्थः जम्बूफलानीव तदा निरास्थः तालेषु खेलन् भगवन् निरास्थः जम्बूफलानीव तदा निरास्थः तालेषु खेलन् भगवन् निरास्थः तदीयभृत्यानपि जम्बुकत्वेन उपागतानग्रजसंयुतस्त्वम् जम्बूफलानीव तदा निरास्थः तालेषु खेलन् भगवन् निरास्थः तदीयभृत्यानपि जम्बुकत्वेन उपागतानग्रजसंयुतस्त्वम् जम्बूफलानीव तदा निरास्थः तालेषु खेलन् भगवन् निरास्थः तदीयभृत्यानपि जम्बुकत्वेन उपागतानग्रजसंयुतस्त्वम् जम्बूफलानीव तदा निरास्थः तालेषु खेलन् भगवन् निरास्थः तदीयभृत्यानपि जम्बुकत्वेन उपागतानग्रजसंयुतस्त्वम् जम्बूफलानीव तदा निरास्थः तालेषु खेलन् भगवन् निरास्थः तदीयभृत्यानपि जम्बुकत्वेन उपागतानग्रजसंयुतस्त्वम् जम्बूफलानीव तदा निरास्थः तालेषु खेलन् भगवन् निरास्थः तदीयभृत्यानपि जम्बुकत्वेन
उपागतानग्रजसंयुतस्त्वं जम्बूफलानीव तदा निरास्थः कालेषु खेलन् भगवन्निरास्तः।